श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ एकोनत्रिंशोऽध्यायः 29வது அத்தியாயம் பக்தி யோகத்தின் உட்கருத்தும் காலத்தின் பெருமையும். தேவஹூதிருவாச்ச லக்ஷணம் மகதாதீனாம் பிரகிருதேः புருஷஸ்ய च स्वरूपं लक्ष्यते मीशां येन तत्पारमार्थिकं यथा सांख्येषु कथितं यन्मूलं तत्प्रचक्षते भक्तियोगस्य मे मार्गं ब्रूहि विस्तरशः प्रभो विरागो येन पुरुषो भगवन् सर्वतो भवेत् आचक्ष्वजीवलोकस्य विविधा मम संसृतिः कालस्येश्वररूपस्य परेषां च परस्य ते स्वरूपं बत कुर्वन्ति यद्धेतोः कुशलं जनाः लोकस्य मिथ्याभिमतेरचक्षुषः चिरं प्रसुप्तस्य तमस्य नाश्रये शान्तस्य कर्मस्वनुविद्धया धिया त्वमाविरासीः किल योगभास्करः. मैत्रेय उवाच इति मातुर्वचस्लक्ष्णं प्रतिनन्द्य महामुनिः आभभाषे कुरु श्रेष्ठ प्रीतस्तां करुणार्दितः. श्रीभगवानुवाच भक्तियोगो बहुविधो मार्गै भामिनि भाव्यते स्वभावगुणमार्गेण पुंसां भावो विभिद्यते अभिसन्धाय यो हिंसां दम्भं मात्सर्यमेव वा संरम्भी भिन्नदृग्भावं मयि कुर्यात् स तामसः विषयान् अभिसन्धाय यश ऐश्वर्यमेव वा अर्चादावर्चयेद्यो मां पृथग्भावः स राजसः कर्मनिर्हारमुद्दिश्य परस्मिन् वा तदर्पणं यजेत् यष्टव्यमिति वा पृथग्भावः स सात्विकः मद्गुणश्रुतिमात्रेण मयि सर्वगुहाशये मनोगतिरविच्छिन्ना यथा गङ्गाम्बसोऽम्बुधौ लक्षणं भक्तियोगस्य निर्गुणस्य ह्युदाहृतम् अहैतुक्यव्यवहिता या भक्तिः पुरुषोत्तमे सालोक्यसाष्टिसामीप्य सारूप्यैकत्वमप्युत दीयमानं न गृह्णन्ति विना मत्सेवनं जनाः स एव भक्तियोगाख्य आत्यन्तिक उदाहृतः येनादिव्रज्य त्रिगुणं मद्भावायोपपद्यते निषेवितेन निमित्तेन स्वधर्मेण महीयसा क्रियायोगेन शस्तेन नातिहिंस्रेण नित्यशः मद्धिष्ण्यदर्शनस्पर्श पूजास्तुत्यभिवन्दनैः भूतेषु मद्भावनया सत्त्वेना सङ्गमेन च महतां बहुमानेन दीनानाम् अनुकम्पया मैत्र्या चैवात्मतुल्येषु यमेन नियमेन च आध्यात्मिकानुश्रवणात् नाम संकीर्तनात् च मे आर्जवेनार्यसङ्गेन निरहङ्क्रियया तथा मद्धर्मणो गुणैरेतैः परिसंशुद्ध आशयः पुरुषस्याञ्जसाभ्येति श्रुतमात्रगुणं हि माम् यथा वातरतो घ्राणम् आवृङ्क्ते गन्ध आशयात् एवं योगरतं चेत आत्मानम् अविकार्यत्
अहं सर्वेषु भूतेषु भूतात्मावस्थितः सदा तमवज्ञाय मां मर्त्यः कुरुतेर्चाविडम्बनं यो मां सर्वेषु भूतेषु सन्तमात्मानमीश्वरं हित्वार्चां भजते मौढ्याद्भस्मन्येव जुहोति सः विशतः परकाये मां मानिनो भिन्नदर्शिनः भूतेषु बद्धवैरस्य न मनःशान्तिमृच्छति अहं मुच्चावचैर्द्रव्यैः क्रिययोत्पन्नया नघे नैव तुष्येऽर्चितोर्चायां भूतग्रामावमानिनः अर्चादावर्चयेतावदीश्वरं मां स्वकर्मकृत् यावन्न वेद स्वहृदि सर्वभूतेष्वस्थितम् आत्मनश्च परस्यापि यः करोत्यन्तरोधरं तस्य भिन्नदृशो मृत्युर्विधते भयमुल्बणम् अत मां सर्वभूतेषु भूतात्मानं कृतालयम् अर्हये ध्यानमानाभ्यां मैत्र्याभिन्नेन चक्षुषा जीवा श्रेष्ठा ह्यजीवानां ततः प्राणभृतः शुभे ततः सचित्ताः प्रवरास्ततश्चेन्द्रियवृत्तयः तत्रापि स्पर्शवेदिभ्यः प्रवरारसवेदिनः तेभ्यो गन्धविदः श्रेष्ठास्ततः शब्दविदो वराः रूपभेदविदस्तत्र ततश्चोभयतोदतः तेषां बहुपदा श्रेष्ठाश्चतुष्पादस्ततो द्विपात् ततो वर्णाश्च चत्वारस्तेषां ब्राह्मण उत्तमः ब्राह्मणेष्वपि वेदज्ञो ह्यर्थज्ञोऽभ्यतिकस्ततः अर्थज्ञात् संशयच्छेता ततः श्रेयान् स्वकर्मकृत् मुक्तसङ्गस्ततो भूयान् अदोग्धा धर्ममात्मनः तस्मान्मय्यर्पिता शेष क्रियार्थात्मा निरन्तरः मय्यर्पितात्मनः पुंसो मयि सन्न्यस्तकर्मणः न पश्यामि परं भूतम् अकर्तुः समदर्शनात् मनसैतानि भूतानि प्रणमेद्बहुमानयन् ईश्वरो जीवकलया प्रविष्टो भगवानिति भक्तियोगश्च योगश्च मया मानव्युदीरितः ययोरेकतरेणैव पुरुषः पुरुषं व्रजेत् एतद्भगवतो रूपं ब्रह्मणः परमात्मनः परं प्रधानं पुरुषं दैवं कर्म विचेष्टितं रूपभेदास्पदं दिव्यं काल इत्यभिधीयते भूतानां महदादीनां यतो भिन्नदृशां भयम् योऽन्तः प्रविश्य भूतानि भूतैरत्यखिलाश्रयः स विष्णुवाक्योऽधियज्ञोऽसौ कालः कलयतां प्रभुः न चास्य कश्चिद्दयितो न द्वेष्यो न च बान्धवः आविशत्यप्रमत्तोऽसौ प्रमत्तं जनमन्तकृत् यद्भयात् वाति वातोऽयं सूर्यस्तपति यद्भयात् वर्षते देवो भगनो भाति यद्भयात् यद्वनस्पतयो भीता लताश्चौषधिभिः सह स्वे स्वे काले विगृह्णन्ति पुष्पाणि च फलानि च स्रवन्ति सरितो भीता नोत्सर्पद्युतदिर्यत अग्निरिन्धे सगिरिभिर्भूर्णमज्झति यद्भयात् नभो दधाति श्वसतां पदं यन्नियमादधः
लोकं स्वदेहं तनुते महान् सप्तभिरावृतं गुणाभिमानिनो देवाः सर्गादिष्वस्य यद्भयात् वर्तन्तेऽनुयुगं येषां वशये तच्चराचरम् सोऽनन्दो अन्तकरः कालो अनादिरादिकृदव्ययः जनं जनेन जनयन् मारयन् मृत्युनान्तकम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कपिलोपाख्याने 39. हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।